अतैक पञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच तं विलोक्य विनिष्क्रान्तम् उज्जिहानमिवोढुपम् दर्शनीयतमं श्यामं पीतकौशेयवाससम् श्रीवत्स वक्ष सम्भ्राजत् कौस्तुभामुक्तकन्धरम् प्रतो दीर्घ चतुर्बाहुं नवकञ्जारुणिक्षणम् नित्यप्रमोदितं श्रीमत्सुखपोलं शुचिस्मितं मुकारविन्दं बिभ्राणं स्फुरन्मकरकुण्डलम् वासुदेवो ययमिते पुमान् श्रीवत्सलाञ्छनः चतुर्भुजोरविन्दाक्षो वनमाल्यति सुन्दरः लक्षणैर्नारदप्रोक्तैर्नाण्यो भवितुमर्हति निरायुधश्चलन् पद्भ्यां योत्स्येनेन निरायुधः इति निश्चित् यवनः प्राद्रवन्तं पराङ्मुखम् अन्वधा वज्जे घृक्षुस्तं दुरापमपि योगिनां हस्तप्राप्तमिवात्मानं हरिणा स पदे पदे नीतो दर्शयता दूरं यवनेशोद्रिकन्दरं पलायनं यदुकुले जातस्य तव नोचितम् इति क्षिपन्ननुगतो नैनं प्रापाहताशुभः एवं क्षिप्तोऽपि भगवान् प्राविशद्गिरिकन्दरम् सोऽपि प्रविष्टस्तत्रान्यं शयानं ददृशे नरम् नन्वसो दूरमाणीय शेते मामिह साधुवत् इति मत्वाच्युतं हूढस्त सम्पदा समताडय सवुत्थाय चिरं सुप्तः शनैरुन्मील्य लोचने दिशो विलोकयन् पार्श्वे तमद्रोक्षेदवस्थितं सत्तावत्तस्य रुष्टस्य दृष्टिपातेन भारत देहजेनाग्निनादग्धो भस्मसाधभवत्क्षणात् राजोवाच को नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव च कस्माद्गुहां गत शिष्ये किं तेजो यवनार्दनः शेषुक उवाच स इक्ष्वाकुकुले जातो मान्धातृतनयो महान् मुचुकुन्द इति ख्यातो ब्रह्मण्य सत्यसङ्गरः स याचित सुरगणैरिन्द्राद्यैरात्मरक्षणे असुरेभ्यः परित्रस्तैस्तद्रक्षां सोऽकरोच्चिरम् लब्ध्वा गुहं ते स्वपालं लब्ध्वा गुहं ते स्वपालं मुचुकुन्दमथा ब्रुवन् राजन् विरमतां कृच्छ्रात् भवान्न परिपालनात् नरलोके परित्यज्य राज्यं निहत कंटकम्।
अस्मान् पालयतो वीर कामास्ते सर्व उञ्झिताः सुता महिष्यो भवतो ज्ञातयो मात्यमन्त्रिणः प्रजाश्च तुल्यकालीया नाधुना सन्ति कालिताः कालो बलीयान् बलिनां भगवानीश्वरो व्ययः प्रजा कालयते क्रीडन् पशुपालो यथा पशून् वरं वृणीष्व भद्रं ते ऋते कैवल्यमद्यनः एक एवेश्वरस्तस्य भगवान् विष्णोरव्ययः एवमुक्त स वै देवानभिवन्द्य महायशाः अशयिष्ट गुआविष्टो निद्रया देवदत्तया स्वापं यातं यस्तु मध्ये बोधयेत्त्वामचेतनः सत्वया दृष्टमात्रस्तो मस्मे भवतो तत्क्षणात् यवने भस्म सान्निते भगवान् सात्वतर्षभः आत्मानं दर्शयामास मुचुकुन्दाय धीमते तमालोक्य घनश्यामं पीतकौशेयवाससं श्रीवत्सवक्ष सम्भ्राजत् कौस्तुभेन विराजितम् चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलम् प्रेक्षणीयं नृलोकस्य सानुरागस्मितिक्षणम् अपि च वयसम्मत्तं मृगेन्द्राधारविक्रमम् पर्यपृच्छन्महाबुद्धेस्तेजसा तस्य धर्षितः शङ्कितशनकैराजा दुर्धर्षमिव तेजसा मुचुकुन्द उवाच क भवानिह सम्प्राप्तो विपिने गिरे गह्वरे पद्भ्यां पद्मपलाशाभ्यां विचरस्युरुकण्टके किं स्वित् तेजस्विनां तेजो भगवान् वा विभावसुः सूर्यसोमो महेन्द्रो वा लोकपालो परोऽपि वा मन्ये त्वां देवदेवानां त्रयाणां पुरुषर्षभं यद्बाधसे गुहाध्वान्तम् प्रदीप प्रभया यथा शुश्रोषतामव्यलीकम् अस्माकं नर पुङ्गव स्वजन्म कर्म गोत्रं वा कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्र ऐक्ष्वाकाक्षत्र बन्धवः मुचुकुन्द इति प्रोक्तो यवनाश्वात्मज प्रभो चिरप्रजागरश्रान्तो निद्रयोपहतीन्द्रियः शयेऽस्मिन् विजने कामं केनाप्युत्तापितोऽधुना सोऽपि भस्मे कृतो नूनम् आत्मीयेनैव पद्मना अनन्तरं भवान् श्रीमान् लक्षितो मित्रशातनः तेजसा ते विशाह्येण भूरिद्रष्टुं न शक्नुमः
अत जसो महाभाग माननीयोऽसि देहिनाम् एवं संभाषितो राज्ञा भगवान् भूतभावनः प्रत्याह प्रहसन्वाण्या मेघनाद गभीरया। श्री भगवान उवाच जन्म कर्माभिधानानि संते मेऽङ्गसहस्रशः न शक्यन्ते नु संख्यातुम् अनन्तत्वान्मयापि क्वचित् रजांसि विममे पार्थिवाण्युरो जन्मभिः गुणकर्माभिधानानि न मे जन्माणि कर्हि चेत् कालत्रयोपपन्नानि जन्मकर्माणि मे नृप अनुक्रमन्तो नैवान्तं गच्छन्ति परमर्षयः तथाप्यद्य तनान्यंग शृणुष्व गदतो मम विज्ञापितो विरिञ्चेन पुराहं धर्मगुप्तये भूमेर्भारायमाणानां असुराणां शयाय च अवतीर्णो यदुकुले गृह आनकदुन्धुभेः वदन्ति वासुदेवेते वसुदेवस्सुतं हि मां कालनेमिर्हतकंसः प्रलम्बाद्याश्च सद्विषः अयं च यवनो दग्धो राजंस्ते तिग्मचक्षुषा सोऽहं तवानुग्रहार्थं गुहामेतामुपागतः भर्तितप्रचोरं पूर्वं त्वयाहं भक्तवत्सलः वरान् वृणेष्व राजर्षे सर्वान् कामान् ददामि ते मां प्रपन्नो जनः कश्चिन् न भूयोर्हतिर्शोचितुम्। श्रीशुक उवाच इत्युक्तस्तं प्रणम्याह मुचुकुन्धो मुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरन् मुचुकुन्ध उवाच विमोहितोऽयं जनयेश मायया त्वदीयया त्वां न भजत्यनर्थधृक् सुखाय दुःखप्रभवेषु सज्जते गृहेषु योषेत् पुरुषश्च वञ्चितः लब्ध्वा जनो दुर्लभमत्र मानुषम् कथञ्चिदव्यङ्गमयत्नतो नघ पादारविन्दं न भजत्य सन्मतेर्गृहान्धकूपे पतितो यथा पशुः ममेष कालोजित निष्फलो गतो राज्यश्रेयोन्न धमदस्य भूपतेः त्मबुद्धे सुतदार कोशभूष्वा सज्जमानस्य दुरन्तचिन्तया कलेवरेऽस्मिन् घटकुड्यसन्निभे निरूढमानो नरदेव इत्यहम् मृतो रथे भाष्वपदात्यनीकपैर्गां पर्यटंस्त्वा गणयन् सुदुर्मदः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रमत्त सहसाभिपद्यसे
शल्ये लिहानो हिरिवाकुमन्तकः पुरारतैर्हेम परिष्कृतैश्चरन् मतङ्गजैर्वानरदेव सञ्जितः स एव कालेन दुरत्ययेन ते कलेवरो विकृमे भस्मसंज्ञितः निर्जित्य दिक्चक्रमभूत विग्रहो वरासनस्थ समराजवन्दितः गृहेषु मैथुन्य सुखेषु योषिताम् क्रीडा मृगपुरुष ईश नीयते करोति कर्माणि तपस्सु निष्ठितो निवृत्त भोगस्तदपेक्षया ददत् पुनश्च भूयेयमहं स्वराडिते प्रवृद्धतर्षो न सुखाय कल्पते भवापवर्गो भ्रमतो यदा भवेत् जनस्य तर्ह्यच्युत सत्समागमः सत्सङ्गमो यर्हि तदैव सद्गतो परावरेशे त्वयि जायते मतिः मन्ये ममानुग्रह ईशते कृतो राज्यानुबन्धापगमो यदृच्छया यः पार्थ्यते साधुभिरेकचर्यया वनं बिभिक्षद्भिरखण्डभूमिशैः न कामयेन्यं तव पादसेवनां तकिञ्चन प्रार्थ्यतमाद्वरं विभो आराध्यकस्त्वां ह्यपवर्गदंहरे वृणीत आर्यो वरमात्मबन्धनम् तस्मात् विसृज्याशिष ईश सर्वतो रजस्तमः सत्त्वगुणानुबन्धनाः निरञ्जनं निर्गुणमद्वयं परं त्वां ज्ञप्तिमात्रं पुरुषं व्रजाम्यहम् चिरमिह व्रजे नार्तस्तप्यमानोऽनुतापैरवितृषडमित्रो लब्ध शान्तिकथञ्चेत् शरणद समुपेतस्त्वत्पदाब्जं परात्मन् न भयमृतमशोकं पाहि मापन्नमीश श्रीभगवानुवाच सार्वभौम महाराज मतिस्ते विमलोर्जिता वरे प्रलोभितस्यापि न कामैर्विहता यतः प्रलोभितो वरैर्यत्वम् अप्रमादाय विद्धि तत् न धीर्मय्येकभक्तानाम् आशीर्भिर्विद्यते क्वचित् यञ्जानानाम भक्तानाम् प्राणायामादिभिर्मणः अक्षेण वासनं राजन् दृश्यते पुनरुत्थितं विचरस्व मयीं कामं मय्यावेशितमानसः अस्त्वेव नित्यदा तुभ्यं भक्तिर्मय्यनपायिनी क्षात्रधर्मस्थितो जन्तोन् न्यवधेर्मृगयादिभिः समाहितस्तत्तपसा जह्यघं मधुपाश्रितः जन्मन्यनन्तरे राजन् सर्वभूतसुहृत्तमः भूत्वा द्विजवरस्त्वं वै मामुपैष्यसि केवलम्
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे मुचुकुन्दस्तुतिर्नामैकपञ्चाशत्तमोऽध्यायः।